श्री सौंदर्य लहरी श्लोकास 86-90 ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशान रिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित् त्रामिह किं पदं ते कीर्तिनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलाम् कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादायन्यस्तं दृशदिदयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डीचरणौ फलानि स्वस्थेभ्यः किसलय कराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमन्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानु सदृशीं आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन्मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवकरणचरणषट्चरणताम्।